प्रपद्येरङ्गनाथस्य पादुकां पद्मरागिणीं पदैकनियतां तस्य पद्मवासामिवाहपराम् अतिवाङ्मनसं विचिन्त्य शौरेः पदरक्षेपदपद्मसौ कुमार्यम् परिपुष्यसि पद्मरागभासा पदवीमाहितपल्लवामिव त्वम् पदपल्लवसङ्गिभिः प्रदीप्तैः अधिकोल्लासिभिरम्ब पद्मरागैः अनलेशयनं क्वचिन्मुरारेः अपि संवादयसीव पादुके त्वम् विवृणोति रङ्गपतिरत्नपादुके त्वयि पद्मरागमणिपद्धति शुभ निबिडोरुसङ्गणनपीडनक्षरन् मधुकैडवक्षतजपङ्कवासनाम् प्रतियन्ति रङ्गपतिपादुके जनाः तव पद्मरागमणिरश्मिसन्ततिम् अभिजग्मुषां तदनुभावकण्डितात् अघसञ्चयात् विगणितामसृक्षताम् पश्यन्ति रङ्गेश्वरपादुके त्वाम् पौराङ्गनास्पर्शितरागबन्धाम् शृङ्गारयोनेर्ज्वलनस्य दीप्तैः अङ्गारजालैरिव पद्मरागैः अवैमिदोषापगमस्य हेतुम् तमोपगां संभृतपद्मरागाम् अशेषवन्द्यां मणिपादुके त्वाम् रङ्गेशसूर्योदयपूर्वसन्ध्याम् अवाप्यपादावनिरङ्गभर्तुः पादाम्बुजे पल्लवसंस्तराभाम् त्वत्पद्मरागद्युतयो भजन्ते कालानलत्वं कलुषाम्बुधेर्णः निसर्गसिद्धं मणिपादरक्षे देवस्य रङ्गावसथ प्रियस्य बालार्कवर्णाः पदपद्मरागं त्वत्पद्मरागाः पुनरुक्तयन्ति पदेन विश्वं मणिपादरक्षे पत्न्या समं पालयतो मुरारेः यशःपयोधौ परिकल्पयन्ति प्रवाळशोभां तव पद्मरागाः अर्चिष्मती काञ्चनपादरक्षे प्रस्तौति ते पाटलरत्नपङ्क्तिः रेकारथाङ्गस्य महः प्रपञ्चम् रङ्गेशपादाम्बुजमद्यभाजः त्वयैव पादावणिशोनरत्नैः बालातपं नूनमुदीरयन्त्या पद्मापतेः पादतलप्ररूढम् रेखाम्बुजं निद्यमभूत् अनिद्रम् नित्यं निजालोकपथं गतानां श्रेयो दिशन्तीं श्रुतपद्मरागाम् महीयसीं माधवपादरक्षे मन्यामहे मङ्गलदेवतां त्वाम् देवस्य रङ्गरसिकस्य विहारहेतोः आत्मानमङ्घ्रिकमले विनिवेद्य पूर्वम् प्रायो निवेदय शिशो न मणिप्रकाशैः प्रत्यूषपद्मकलिकां पदरक्षिणि त्वम् प्रत्यङ्मयस्य कविषप्रणवेन देवी प्रक्षेपणाय परमार्थविदां मुनीनाम् प्राज्यां मुकुन्दचरणावणिपद्मरागैः परिजायपावकशिखां भवतीं प्रतीमः सम्पद्यते तव पदावनिपद्मरागैः प्रस्थानमाङ्गलिकहोमहुताशनश्रीः क्षीराहुतिर्भवति यत्र विकल्पगङ्गा रङ्गेश्वरस्य रुचिरानखरश्मिधारा आमुञ्चतामरुणयावकपङ्कलक्ष्मीम् शोणाश्मनां तव पदावणिकान्तियोगात् पद्मासहायपदपद्मनखाश्रयन्ते सन्ध्यानुरञ्जितसुधाकरबिम्बशोभाम् स्थाने तवाच्युतपदावनि पद्मरागाः तेजोमयाः प्रशमयन्ति तमो मदीयम् च
चित्रं तदेतदिह यज्जनयन्ति नित्यं रागात्मकेन महसा रजसो निवृत्तिं पद्माकरान्तरविकासिनिरङ्गभर्तुः पीत्वा पदावनि मधूनि पदारविन्दे शोणोपलद्युतिमयीं शुभकप्रचाराम् मन्ये बिभर्षि महतीं मदरागशोभाम् पादावनि प्रसुमरस्य कलेर्युगस्य प्रायेण सम्प्रति निवारयितुं प्रवेशम् श्रीरङ्गसीम्नि तव शोणमणिप्रसूतः प्राकारमग्निमयमारभते प्रकाशः लीलागृहान्तरविहारिणिरङ्गनाथे लाक्षारसैररुरनत्नमयूखलक्ष्यैः प्रायेण रञ्जयति पादसरोजयुग्मम् सैरन्ध्रिकेव भवती मणिपादरक्षे रङ्गेशितुर्विहरतो मणिपादरक्षे रथ्यान्तरे सुमनसः परिकीर्यमाणाः त्वत्पद्मरागकिरणच्छुरणाद्भजन्ते सन्ध्यातपान्तरिततारकपङ्क्तिलक्ष्मी रङ्गाधिराजपदरक्षिणि बिभ्रतस्त्वाम् गङ्गातरङ्गविमले गिरिशस्य मौलौ संवर्धयन्ति महसा तव पद्मरागाः शैलात्मजा चरणयापकपङ्कलक्ष्मी शरणमुपगतानां शर्वरीं मोघरूपाम् शमयितुमुदयस्थान्मन्महे बालसूर्यान् पदसरसिजयोगाद्रङ्गनाथस्य भूयः परिणमदरुणिर्नः पादुके पद्मरागान् हरिपदरुचिराणां पादुके तावकानाम् अरुणमणिगणानां नूनमर्धेन्दुमौलिः प्रणतिसमयलग्नां वासनामेव धत्ते कलमकणिशकान्तिस्पर्धिनीभिर्जटाभिः प्रतिविहरणमेते पादुके रङ्गभर्तुः पदकमलसगन्धाः पद्मरागास्त्वदीयाः तरुणतपनमैत्रीमुद्वहद्भिर्मयूखैः स्थलकमलविभूतिं स्थापयन्त्यव्यवस्थाम् अयमणितरभोगान् रञ्जयन् वीतरागान् अरुणमणिगणानां तावकानां प्रकाशः मधुरिमुपदरक्षे मङ्क्षुजाज्ज्वल्यमानः शलभयति जनानां शाश्वतं पापराशिं प्रचुरनिगमगन्धाः पादुके रङ्गभर्तुः पदकमलसमृद्धिं प्रत्यहं भावयन्तः दधति सकलयन्तो गाढमन्तस्तमिश्रं समुचितमरुणत्वं तावकाः पद्मरागाः लाक्षालक्ष्मीमधररुचके रङ्गिणः पादरक्षे वक्त्राम्बोजे मदपरिणतिं पद्मरागद्युतिस्ते करुणोपान्ते किसलयरुचिं देवि सेवानतानां सीमन्ते च त्रिदश सुदृशां सौतिसिन्दूरशोभाम् अरुणमणयस्तवैते हरिपदरागेन लब्धमहिमानः गमयन्ति चरणरक्षे द्युमनिगणं ज्योतिरिङ्गणताम् इति श्रीपादुकासहस्रे पद्मरागपद्धतिः